श्रीशेषशैल सुनिकेतन दिव्यमूर्ते नारायणाच्युत हरे नलिनायताक्ष लीलाकटाक्ष परिरक्षित सर्वलोक श्रीवेंकटेश मम देहि करावलंबम्। श्री श्रीनिवासं श्रितपारिजातं श्री वेंकटेशं मनसा स्मरामि। विश्वस्मै नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। विष्णवे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। वषट्काराय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भूतभव्य भवत्प्रभवे नमः श्री वेंकटेशं मनसा स्मरामि। भूतकृते नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भूतभृते नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भावाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भूतात्मने नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भूतात्मने नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। परमात्मने नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। मुक्तानां परमाय गतये नमः श्री वेंकटेशं मनसा स्मरामि। अव्ययाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। पुरुषाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। साक्षिणे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। क्षेत्रज्ञाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। अक्षराय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। योगाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। योगविदां नेत्रे नमः श्री वेंकटेशं मनसा स्मरामि। प्रधानपुरुषेश्वराय नमः श्री वेंकटेशं मनसा स्मरामि। नारसिंहवपुषे नमः श्री वेंकटेशं मनसा स्मरामि। श्रीमते नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। केशवाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। सर्वस्मै नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। शर्वाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। शिवाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। स्थाणवे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भूतादये नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। निधये व्ययाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। संभवाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भावानाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। भर्त्रे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। प्रभवाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। प्रभवे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। ईश्वराय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। स्वयंभुवे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। शंभवे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। आदित्याय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। पुष्कराक्षाय नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि। धात्रे नमः श्री श्रीनिवासं श्री वेंकटेशं मनसा स्मरामि।
सिद्धात्रे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि ऋषिकेशाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि पद्मनाभाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि अमरप्रभवे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि विश्वकर्मणे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि मनवे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि स्थविष्ठाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि शाश्वताय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि कृष्णाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि प्रतर्धनाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि लोहिताक्षाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि पवित्राय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि ईशानाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि प्राणदाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि प्राणाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि ज्येष्ठाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि श्रेष्ठाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि प्रजापतये नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि भूगर्भाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि माधवाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि ईश्वराय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि विक्रमिणे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि धन्विने नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि मेधाविने नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि विक्रमाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि क्रमाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि अनुत्तमाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि कृतये नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि कृतिने नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि आत्मवते नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सुरेशाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि शरणाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि शर्मणे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि विश्वरेतसे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि प्रजाभवाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि अग्ने नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि व्याळाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि प्रत्ययाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि अजाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सर्वेश्वराय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सिद्धाय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सिद्धये नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सिद्धे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि अच्युताय नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि वृषाकपये नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सर्वादये नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सर्वयोगविनिस्तृताय नमः श्री वेङ्कटेशं मनसा स्मरामि वसवे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि सर्वयोगविनिस्तृताय नमः श्री वेङ्कटेशं मनसा स्मरामि वसुमनसे नमः श्री श्रीनिवासं श्री वेङ्कटेशं मनसा स्मरामि
समात्मने नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि सच्चाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि संहिताय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि असंहिताय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि समाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि अमोघाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वृषकर्मणे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वृषाकृतये नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि रुद्राय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि बहुशिरसे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि बभ्रवे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि अमृताय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वरारोहाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि महातपसे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि सर्वगाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि विश्वक्सेनाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वेदाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वेदविदे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वेदाङ्गाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वेदविदे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि कवये नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि लोकाध्यक्षाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि सुराध्यक्षाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि कृताकृतया नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि चतुरात्मने नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि चतुर्भुजाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि राजिष्णवे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भोजनाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भोक्त्रे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि सहिष्णवे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि अनघाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि विजयाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि चेत्रे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि पुनर्वसवे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि उपेन्द्राय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वामनाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भ्रांशवे नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि अमोघाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि शुचये नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि ऊर्जिताय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि अतीन्द्राय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि संग्राहाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि सर्गाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि नियमाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि यमाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वेद्याय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वैद्याय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि वीरघ्ने नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि माधवाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि मधुने नमः मधवे नमः श्रीवेङ्कटेशं मनसा स्मरामि महोत्साहाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि
మనసా స్మరామి. మహాశక్తయే నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసా స్మరామి. మహేశ్వాసాయ నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసా స్మరామి. మహీభర్త్రే నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసా స్మరామి. అనిరుద్ధాయ నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసా స్మరామి. గోవిందాయ నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసా స్మరామి. శ్రీమతే నమః శ్రీ శ్రీనివాసం శ్రీ వెంకటేశం మనసా స్మరామి. శ్రీ శ్రీనివాసం మనసా స్మరామి శ్రీ వెంకటేశం మనసా స్మరామి. శ్రీ శ్రీనివాసం మనసా స్మరామి శ్రీ వెంకటేశం మనసా స్మరామి. శ్రీ వెంకటేశం మనసా స్మరామి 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 శ్రీ आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणि यशोदेहि रनं देहि सर्वकामां च देहि मे सन्तानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनि पुत्रान् देहि धनं देहि सर्वकामां च देहि मे मंगलकारिणि मंगलरूपिणि मंगलदेवि नमोस्तुते मंगलकारिणि मंगलरूपिणि मंगलदेवि नमोस्तुते विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणि विद्यां देहि कलां देहि सर्वकामां च देहि मे धनलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यनाशिनि धनं देहि श्रियं देहि सर्वकामां च देहि मे मंगलकारिणि मंगलरूपिणि मंगलदेवि नमोस्तुते मंगलकारिणि मंगलरूपिणि मंगलदेवि नमोस्तुते धान्य
देहि मे मङ्गलकारिणि मङ्गलरूपिणि मङ्गलदेवि नमोऽस्तुते मङ्गलकारिणि मङ्गलरूपिणि मङ्गलदेवि नमोऽस्तुते जयलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे जयं देहि शुभं देहि सर्वकामां च देहि मे भाग्यलक्ष्मी नमस्तेस्तु सौमाङ्गल्यविवर्धिनि भाग्यं देहि श्रियं देहि सर्वकामां च देहि मे मङ्गलकारिणि मङ्गलरूपिणि मङ्गलदेवि नमोऽस्तुते मङ्गलकारिणि मङ्गलरूपिणि मङ्गलदेवि नमोऽस्तुते कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते कीर्तिं देहि